ॐ नमः शिवाय। श्री शिवमंगलाष्टकम्। भवाय चंद्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मंगलम्। वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम्। भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम्। सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम्। मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलम्। गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम्। सद्योजाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम्। सदाशिवस्वरूपाय नमः तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम्। महादेवस्य देवस्य जः पठेन् मङ्गलाष्टकम् सर्वार्थं सिद्धिमाप्नोति स सायुज्यं ततः परम्। महादेवस्य देवस्य जः पठेन् मङ्गलाष्टकम् सर्वार्थं सिद्धिमाप्नोति स सायुज्यं ततः परम्। स सायुज्यं ततः परम्। स सायुज्यं ततः परम्। इति श्री शिवमंगलाष्टकम् सम्पूर्णम्। ॐ नमः शिवाय।